श्रीमद्भागवते महापुराणे तृतीयस्कन्धे अथ अष्टमोऽध्यायः। मैत्रेय उवाच। सत्सेवनीयो बत पूर्ववंशो यल्लोकपालो भगवत्प्रधानः बभूवितेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णम्। सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः। आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्डसत्त्वं विविस्तवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोऽन्वपृच्छन्। स्वमेव दिष्ण्यं बहुमानयन्तं यं वासुदेवाभितमामनन्ति प्रत्यग्धृताक्षाम्बुजकोशमीषद् उन्मीलयन्तं विबुधोदयाय। स्वर्धुन्युदार्त्रैः स्वजटाकलापैः उपस्पृशन्तश्चरणोपदानं पद्मं यदर्च्छन्त्य हि राजकन्याः सप्रेम नानाबलिभिर्वरार्ताः। मुहुर्गृणन्तो वचसानुराग स्खलत्पदेनास्य कृतानि तज्ञाः किरीटसाहस्रमणिप्रवेक प्रत्योतितोद्धाम पनासहस्रम्। प्रोक्तं किलैतद् भगवत्तमेन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय। साङ्ख्यायनः पारमहंस्य मुख्यो विवक्षमानो भगवद्विभूतिः जगादसोऽस्मद्गुरवेऽन्विताय पराशरायात बृहस्पतेश्च। प्रोवाच मह्यं सदयालुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यं सोऽहं तवैतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय। उदाप्लुतं विश्वमिदं तदासीद् यन्निद्रयामीलितदृङ्यमीलयत् अहीन्द्रतल्पेदि शयान एकः कृतक्षणस्वात्मरतौ निरीहः। सोऽन्तः शरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयानः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुणिरुद्धवीर्यः। चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया सातितकर्मतन्त्रो लोकानपीतान् तदृशेष्वदेहे। तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः अन्तर्गतोऽर्तो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सूष्यंस्तदा विद्यतनाभिदेशात्। स पद्मकोशः सहसोदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योदयन्नाग इवात्मयोनिः। तल्लोकपद्मं सवुयेव विष्णुः प्राविविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत्। तस्यां स चाम्बोरुह कर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रः चत्वारि लेभेनुदिशं मुखानि। तस्माद्युगान्तश्वसनावघूर्न जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमुलोकतत्त्वम् नात्मानमद्धा विददाति देवः। कयेष योऽसाव् अहमब्जपृश्च एतत् कुतो वाब्जमनन्यदप्सु अस्ति ह्यदस्तादिह किञ्चनैतत् अधिष्ठितं यत्र सतानुभाव्यम्। स इत्थमुद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश नार्वागतस्तत्करणालनाल नाभिं विचिन्वंस्तदविन्दताजः। तमस्य पारे विदुरात्मसर्गं विचिन्वतोऽभूत् सुमहां स्त्रिनेमिः यो देहभाजां भयमीरयानः परीक्षिणोत्यायुरजस्य हेतिः। ततो निवृत्तो प्रतिलब्धकामः स्वदिष्ण्यमासाद्य पुनः स देवः शनैर्जितश्वासनिवृत्तचित्तो न्यषीददारूढसमाधियोगः। कालेन सोऽजः पुरुषायुषाभि प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव बाधम् अपश्यतापश्यत यन्न पूर्वम्। मृणालगौरायत शेषभोग पर्यङ्क एकं पुरुषं शयानम् पनातपत्रायुतमूर्धरत्न द्युभिर्हदत्वान्तयुगान्ततो ये। प्रेक्षां क्षिपन्तं हरितोपलाद्रेः सन्ध्याभ्रणीवेरुरुग्ममूर्ध्नः रत्नोददारौषधि सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्ग्रेः।
आयामतो विस्तरत स्वमान देहेन लोकत्रय संग्रहेन विचित्र दिव्याभरणांशुकानां कृतश्रियापाश्रितवेषदेहम् पुंसां स्वकामाय विविक्तमार्गैः अभ्यर्षतां कामदुकाङ्घ्रिपद्मं प्रदर्शयन्तं कृपयानकेन्दु मयूकभिन्नाङ्गुलिचारुपत्रम् मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनादरबिम्बभासा प्रत्यर्हयन्तं शुनसेन सुभ्रुवा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्ददनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन परार्ध्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रशाकम् अव्यक्तमूलम् भुवनाङ्घ्रिपेन्द्रम् अहीन्द्रभोगैरधिवीतवल्शम् चराचरौको भगवन्महीन्द्रम् अहीन्द्रबन्धुम् सलिलोपगूढम् किरीटसाहस्रहिरण्यशृङ्गम् आविर्भवत्कौस्तुभरत्नगर्भम् निवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिम् सूर्येन्दुवाय्वग्न्यगमम् त्रिधामभिः परिक्रमत्प्रादनिकैर्दुरासदम् तर्ह्येव तन्नाभिसरः आत्मानमम्बस्वशनं वियच्छ ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः सकर्म बीजं रजसोपरक्तः प्रजासि सृक्षन् नियदेव दृष्ट्वा अस्तौद्विसर्गापि मुखस्तमीड्यम् अव्यक्तवर्त्मन्यभिवेशितात्मा इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे 8मोऽध्यायः।